नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगताञ्चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौशतमतिज्वालाकरं वीकरं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया ज्वालोग्रसकलामरातिभयदक्ष्वेलः कथं वा त्वया दृष्टः किं च करे द्रुतः करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्धगुटिका वा कण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं सिंहो लं वा सकृदेवदेव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमप्यालोकनम् मादृशाम् स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किम् प्राथनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति भव धैर्यं चेदृशमात्मनस्ति चान्यै कथं लभ्यते भ्रस्य देवगणं त्रसन्मुनिगणं न स्यत्प्रपञ्चं लयम् पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयप्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया सिंहो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् तत्त्वं मन्त्रमुदीरयन् निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायाम्बुधिमादरेण सुमनःसङ्घसमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मधित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते मूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतपुष्करलक्षितो पुष्करलक्षितो भवति चेदानन्दपादो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकस् सुचरितः पापं विनाशं गतम् कामक्रोधमदादयो विगलिताः काला सुखाविष्कृताः ज्ञानानन्दमहौषधि सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धियन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिताम्बोरासि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वे सभीतिः कुतः